नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। सर्वकारेण फास्फेटिक तथा पोटाशिक उर्वरकयोः कृते अस्य वर्षस्य ग्रैष्मिक इति खरीफ संस्थानां कृते पोषकाधारित अनुदानमूल्यानि अनुमोदितानि। नवदिल्ल्यां प्रसारमाध्यमान् सम्बोधयन् सूचना प्रसारणमन्त्री अश्विनी वैष्णवः अवदत् यत् अस्य वर्षस्य खरीफ सत्रस्य कृते प्रायः 1,40,000 कोटिरूप्यकाणां तात्कालिक आयव्यय इत्यस्य आवश्यकता भविष्यति। सः अवदत् यत् अनेन कृषकाणां कृते सुलभमूल्येन उर्वरकानाम् उपलब्धता सुनिश्चितं भविष्यति। प्रहलादपुरातः टोडीमोड् पर्यन्तं 140 किलोमीटर् सुदीर्घस्य जयपुर मेट्रो फेज द्वितीयस्यापि सर्वकारेण अनुमोदनं कृतम्। श्री वैष्णवः अवदत् यत् अस्मिन् 36 स्थानकानां समावेशः भविष्यति तथा च अस्यां परियोजनायां 13,000 कोटिरूप्यकाणां व्ययः भविष्यति। एषा परियोजना राजस्थान मेट्रो रेल कॉर्पोरेशन लिमिटेड इत्यनेन कार्यान्वितं भविष्यति यत् भारत सर्वकारस्य राजस्थान सर्वकारस्य च समान संयुक्त उद्यमः अस्ति। पश्चिम एशिया द्वन्द्वस्य मध्ये सम्पूर्णे देशे खनन क्षेत्रेषु ऊर्जा केन्द्रेषु च कृष्णाङ्गारस्य पर्याप्तः भण्डारः वर्तते इति प्रशासनेन दृढीकृतम्। नवदिल्ल्यां पश्चिम एशियायाः वर्तमानस्थित्याम् अन्तामन्त्रालयीय विवरणं सम्बोधयन् अंगारमन्त्रालयस्य संयुक्त सचिवः संजीव कुमार कस्ती इत्येषः अवदत् यत् अंगारस्य मूल्ये वृद्धिः नाभवत्। पेट्रोलियम प्रकृति गैस मन्त्रालयस्य संयुक्त सचिवा सुजाता शर्मा इत्येषा अवदत् यत् सम्पूर्णे देशे एलपीजी पेट्रोल डीजेल ईन्धनानि पर्याप्तमात्रायाम् उपलभ्यन्ते सामान्य आपूर्तिः अपि प्रचलति। अमेरिका ईरान देशयोः मध्ये जातस्य सन्धेः भारतेन स्वागतं कृतम्। एकस्मिन् वक्तव्ये विदेश मन्त्रालयेन आशा प्रकटिता यत् अनेन पश्चिम एशिया देशे चिरस्थायी शान्तिः होर्मुज़ जलसन्धिना नौवहनस्य निर्बाध्य आवागमनं वाणिज्यस्य वैश्विक प्रवाहः च भविष्यति। मन्त्रालयः अवदत् यत् भारतं निरन्तरं युद्धविरामाय संवादं कूटनीतिं च समर्थयति यत् संघर्षस्य शीघ्र समाप्त्यर्थम् आवश्यकम् अस्ति। मन्त्रालयेन अग्रे उक्तं यत् विवादेन पूर्वमेव जनेषु महती क्लेशः अभवत्। वैश्विक ऊर्जा आपूर्तिः व्यापारजालानि च बाधिताः अभवन्। अत्रान्तरे ईरान देशस्य स्थित्यानुसारम् ईरान देशे भारतीय दूतावासेन सम्प्रति ईरान देशे स्थितेभ्यः भारतीय नागरिकेभ्यः दूतावासेन सह समन्वयेन दूतावासेन सूचितान् मार्गान् उपयुज्य ईरान देशात् शीघ्रं निर्गन्तुं सूचितम् अस्ति। परामर्शपत्रे उक्तं यत् दूतावासेन सह पूर्व परामर्शेन समन्वयेन च विना कस्यापि अन्तर्राष्ट्रीय स्थलमीयायां प्रवेष्टुं प्रयासः न करणीयः। भारतीय रिजर्व बैंकेन 5.25% यावत् वृद्धिमानम् अपरिवर्तितम् एव स्थापितम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् प्रधानमन्त्री मुद्रा योजना यूनां मध्ये स्वजीविका उपवर्जने संवर्धनार्थम् अत्यधिकं लाभप्रदं सिद्धं च अस्ति। 15,2000 वर्षे आरब्धा इयं योजना अद्य 11 वर्षाणि पूरयति। सामाजिक माध्यम सन्देशे श्री मोदी अवदत् यत् योजनायाः सफलतया ज्ञायते यत् यदा जनान् समुचितानि अवसराणि दीयन्ते तदा ते स्वावलम्बी भवितुं शक्नुवन्ति। राष्ट्रस्य प्रगतेः कृते महत्वपूर्णं योगदानं च दातुं शक्नुवन्ति। अद्यावधिः प्रधानमन्त्री मुद्रा योजनायाः अन्तर्गतं प्रायः 58 कोटिरूप्यकाणां ऋणानि स्वीकृतानि सन्ति। असम केरला केन्द्रशासित पुदुचेरी प्रदेशेषु विधानसभा निर्वाचनाय सर्वाः सज्जताः सम्पन्नाः जाताः। असम राज्ये 26,100 आसनानां कृते, केरल राज्ये 40,100 आसनानां कृते, पुदुचेरी राज्ये 30 आसनानां कृते च निर्वाचनं भविष्यति।
स्वतन्त्रं निष्पक्षं शान्तियुतं च मतदानं निश्चेतुं सुरक्षाव्यवस्थाः दृढीकृतानि प्रशासनिक उपायानि च प्रयुज्यन्ते। एतदतिरिच्य तमिळुनाडुराज्ये एकचरणीय मतदानस्य, पश्चिमबङ्गालराज्ये च प्रथमचरणस्य मतदानस्य नामाङ्कनपत्राणां प्रत्यावर्तनस्य अद्य अन्तिमः दिवसः अस्ति। पश्चिमबङ्गालराज्ये द्वितीयस्य चरणस्य नामाङ्कनपत्रस्य कृते अपि अद्य एव अन्तिमः दिवसः वर्तते इति वार्ताः। धन्यवादाः।